ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते कौमुदीयं विरच्यते। सिद्धान्तकौमुद्याः कारकप्रकरणम् अस्माभिः अधीयते। तत्र सतिसप्तम्याः कानिचन उदाहरणानि अत्र प्राप्तानि मया, तानि दर्शयामि पुनः एकवारं। तं पठित्वा अग्रिमाणि सूत्राणि पठनीयानि। अत्र एतेषाम् अर्थः भवन्तः कर्तुं पारयन्ति। अधुना सरलम् एव अस्ति। एकैकं पश्यामः। उदाहरणम् एवमस्ति, पितरी आगच्छति सति। पितरी आगच्छति सति पुत्रः प्रत्यागच्छति। अस्य कः अर्थः? अत्र आगच्छति इति क्रियापदवत् यद्यपि दृश्यते, किन्तु तत् क्रियापदं नास्ति। कः प्रयोगः अयं जानन्ति वा? कः प्रत्ययः अस्ति तत्र उपयुक्तः? क्षम्यताम्, उच्चतु पुनः। उच्चता सप्तमी सप्तमी अस्ति, आगच्छति, सप्तमी। किन्तु प्रत्ययः कः? च प्रत्यय अस्ति वा तव प्रत्यय अस्ति वा तवतु वर्तते? शत्रु शत्रुप्रत्ययं यदि चालयामः, एकम् उदाहरणं वदामि। शत्रुप्रत्ययं प्रथमा विभक्तौ गच्छन् गच्छन्तौ गच्छन्तः इति पुल्लिङ्गे, यथा भगवान् भगवन्तौ भगवन्तः अथवा भवान् भवन्तौ भवन्तः, तथैव अत्र किञ्चित् एकवचने भेदः, किन्तु अन्यत् सर्वं भगवत्वत् अथवा भवान्वत् प्रचलति अयं शब्दः। तस्य सप्तमी यदि भगवान् इति शब्दस्य सप्तमी यदि कुर्मः, किं भवति? भगवती सप्तमी विभक्ति एकवचनं। भवान् इति शब्दस्य भवति इति अपि सप्तमी एकवचनं। तथैव आगच्छन् इति शब्दं यदि चालयामः, आगच्छन् आगच्छन्तौ आगच्छन्त आगच्छन्तम् आगच्छन्तौ आगच्छतः आगच्छता आगच्छद्भ्याम् आगच्छद्भि आगच्छति आगच्छद्भ्याम् आगच्छद्भ्यः आगच्छतः आगच्छद्भ्याम् आगच्छद्भ्यः आगच्छतः आगच्छतोः आगच्छताम् आगच्छति, इदं रूपमस्ति सप्तमी एकवचनं। पितरी आगच्छति सति, when pita was coming, father was coming, so it is actually shatru pratyay is used for present continuous tense, present continuous. So while father was coming, he came back or he comes back. That is how we can put it. Ravi is coming when his father returns from the office. कार्यालयात् पितरी आगच्छति सति पुत्रः प्रत्यागच्छति। रवि अथवा पुत्र, the son comes back when father is returning from office. That way we can put. Okay, next one. शिक्षके आगच्छति सति छात्राः उत्थितवन्तः. When the teacher came, the students stood up. उत्थितवन्तः इति भूतकालः तत्र प्रयुक्तः। When teacher was coming, actually आगच्छति सति, translation is not correct. शिक्षके आगच्छति सति, it is शत्रु प्रत्यय, it is continuous tense, so it should be when teacher was coming or teacher is coming, the students stood up. That way we should put it. Hanji, do you want or to? while teacher is coming? While teacher is coming, students
stood up. Now प्रदीपे स्नानं कुर्वती सति, again कुर्वन् इति शत्रुप्रत्यय, कुर्वत् इति शत्रुप्रत्यय, तस्य कुर्वती इति कुर्मः। प्रदीपे, अत्र इदं वाक्यं कर्तरि अस्ति उत कर्मणि अस्ति जानन्ति वा? मया पूर्वमेव उक्तं, कर्तरि 7277 इति उक्तं, कर्मणि 3777 इति उक्तं। तद् यदि भवन्तः स्मरन्ति तर्हि अस्य प्रयोगस्य ज्ञानं भविष्यति। प्रदीपे, प्रदीपः यदा स्नानं करोति तदा जलागमनं स्थगितं। तस्य एव पुनः किं, प्रदीपे इति सप्तमी, कर्ता आसीत् तस्य सप्तमी कृता, स्नानम् इति कर्म तत् तथैव स्थापनीयं कर्तरि प्रयोगे। प्रदीपे स्नानं कुर्वन् इत्यस्य सप्तमी, कुर्वती सति जलागमनं स्थगितम् इति एकम्। अत्र बहूनि उदाहरणानि सन्ति, अहं ग्रुप् मध्ये स्थापयिष्यामि। अस्तु, पुत्रेषु आगच्छत्सु सत्सु बहुवचनस्य प्रयोगः कृतः। माता सन्तुष्टा, when her children came, again they are just were coming, okay, when her children were coming, while her children were coming, the mother was happy, the mother became happy, that way we get. The janeshu kolahalam kurvatsu satsu chorah palayitavan, the thieves ran away when people were raised up, or those people were blabbering or doing kalaha. Kapeshu pashyatsu. I have a question. The second example, Pitari agachati. You said that agachati is Shatru pratyanta rupa. like Shatru pratyaya, but agachati is like a titaha anti, right? It is like a verb. Seems that, but we need to understand the structure of sentence, right? If you understand, see, if there is a kriya padam, it should not be pitari, it should be pita agachati. Yada pita agachati, that time agachati would be kriya padam. But if karta is in saptami, we need to understand agachati would not be kim kriya padam. You have to understand whole sentence, then only you will come to know whether this is sati saptami or samanya vakyam. तत्र स्पष्टमेव भवति खलु। गत उदाहरणे पश्यन्तु, कुत्र आसीत्, पितरि, पितरि इति सेवन्थ केस, आगच्छति इति, it after that again they have added sati. By looking at sati padam you will come to know. If they don't add, then again sentence will not be correct if you just say kriya padam. Why? Because pitari agachati, saptami vibhakti cannot be used with samanya, right? That's how we will. Yeah. Okay. Thank you so much. कपिषु पश्यत्सु सत्सु हनुमान समुद्र लंघनं कृतवान्। हनुमान समुद्र लंघनं कृतवान् कदा? While the monkeys were watching him, the monkeys were seeing Hanuman, he just crossed over the ocean. सीतायां चिन्तयन्त्यां सत्यां रामदूतः आगतः। रामदूतः आगतः कदा? While Sita were thinking about Rama, chintayati can be taken as thinking, or when she was doing chintanam. While Sita was, athva Sita is, was we should use, Sita was thinking of, or when Sita was thinking, Ramadutah agatah, Ramadut came, Hanuman came. Okay. Vanarishu phalam chorayantishu satishu pitruvyah prakoshtam pravishtavan. What is the meaning of this sentence? Now you try. While Vanari was वानरी जब फल चुरा रही थी, तभी
मैं क्या बोलते अंकल अंकल प्रकोष्ठ रूम में तभी अंकल रूम में प्रविष्ट हुए, रूम आ में गए। वानरीषु बहुवचनमस्ति इति कृत्वा तस्य बहुवचनमपि प्रयोक्तव्यं। वानरीषु पल फलं चोरयन्तीषु सतीषु while monkeys, female monkeys were stealing the fruit, that time uncle entered into the room. नारीषु जल्पन्तीषु सतीषु अंधकारः प्रसृतः. So now who wants to explain this? Explain in the sense, make it into English. अत्र while ladies अत्र शकारः लुप्तः दृश्यते, टाइपो वर्तते. वदन्तु. while ladies were talking, that time it became dark. Okay. Next. गायिकासु गायन्तीषु सतीषु श्रोतारः सन्तोषमनुभूतवन्तः. अस्य वाक्यस्य कः अर्थः? सर्वैः वक्तव्यं एकैकवारम्. So while the singer, wait, I can't see now. Okay. Okay. While the singer was singing, the audience experienced happiness. Correct. Next one. शबर्यां ध्यायन्त्यां सत्यां रामः प्रत्यक्षः जातः. While Shabri was meditating, Rama appeared there. Rama appeared in front of her. सर्वेषु शयानेषु अत्र शत्रुप्रत्ययः नास्ति, अत्र शानच् प्रत्ययः वर्तते. शयान शेते इति आत्मनेपदी धातु इति कृत्वा यत्र यत्र आत्मनेपदं भवति तत्र सर्वत्रापि शानच् प्रत्ययस्य उपयोगः. यत्र यत्र क्रियापदं परस्मैपदिनः भवति तत्र तत्र शत्रुप्रत्ययः. अधुना सर्वत्रापि शानच् प्रत्ययानाम् उदाहरणानि अत्र प्रदीयन्ते. उच्यताम्, अर्थः समानमेव उभावपि. वदन्तु. सर्वेषु शयानेषु सत्सु चोरः गृहं प्रविष्टवान्. सरलं वर्तते. When all were sleeping, thief came into the room. हरौ चेष्टमाने सति शिशुः अधः अपतत्. हरिनाम्नः कश्चन व्यक्तिः, तस्य शिशुः अधः पतत्. कदा? चेष्टमाने सति. चेष्टा क्रियायां भवति. क्रिया इति अर्थः तस्य भवति. when he was doing चेष्टा, he was doing some क्रिया, शिशुः अधः अपतत्. शिशुः अधः अपतत्. सरलं वर्तते. गोविन्दे प्रतीक्षमाणे सति पत्रवितारकः आगतः. What is the meaning of this sentence? While Govinda was waiting, postman came. लतायाम् एधमानायां सत्यां कीटाः बाधन्ते. एधमानायाम्, एधवृद्धौ. बोलो. So when the creeper was growing, the insects were bothering. Afflicted. They got afflicted. What? Affected. Sorry. They got affected. Badhate. Badhante. No, I'm sorry, I didn't understand the meaning of that sentence. When bugs affect the plants. Okay. यहाँ attacks ऐसा अर्थ लेना पड़ेगा. लतायाम एधमानायाम सत्याम कीटाः लताम बाधन्ते, ऐसा अर्थ करिए.
Okay. कीटाः So the लतां बाधन्ते. insects. Okay. Okay. So the insects bother the creeper. Creeper, correct. While growing, that creeper, when that creeper was growing up, kitas, insects were हा creating some badha to that lata. Latasu kampamanasu satsu phalani patitani. Kampamana, shaking, were latas were shaking. That time phalani patitani, fruits fell down. fruits. वृक्षे कंप्यमाणे फलं पतितं. सरलम्, एतत् सरलं वर्तते. शीघ्रं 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 वदन्तु. एकैकं Can't see. Can't see. You have to zoom in a little bit. When छात्रेषु आगच्छत्सु शिक्षकः पाठम् आरब्धवान्. So when the students came, while the students were coming, अत्र I don't know. किं तथा Then the teacher started teaching. वस्तुतः तत्र छात्रेषु आगच्छत्सु सत्सु शिक्षकः पाठम् आरभते इति वाक्यं भवेत्. आरब्धवान्, आगच्छसु, they were coming. While they were coming, that time he started teaching. That kind of sentence looks little bit weird, but it's Yeah. जल्पन्त्यां गृहिण्यां पतिः गृहम् आगतवान्. अस्य महिलायां While the women आसीत्. were sorry. जी, continue. While the women were arguing, the husband entered the house. Arguing in the sense they were blabbering, jalpanti, arguing. Arguing or Jalpanti, gossiping. Gossiping, yeah. Gossiping is. Gossiping. Jalpanti means what? Gossiping or just baat karna? Jalpati. Jalpa is useless talk. Oh, okay. I think when women are talking, it becomes useless talk. That's how I told he might be little bit, he has some rosh on Mahila Mandal. That's how he has written that kind of sentences. Okay, but usually it is common, so he might have that. In Bengali language, they call it Galpa. Achha. Okay. Now here pratyay has changed. Now we are focusing on ta pratyaya. Okay. सत् सप्तमी सेम टॉपिक. त प्रत्यंत रूपम. सूर्ये अस्तं गते सति वयं गृहं प्रत्यागताः. अत्र उभयत्र भूतकालः अस्ति. वदन्तु शीघ्रं शीघ्रम्. एतेषामपि अर्थः दत्तः. When Already the meaning is It's already there, yeah. शिक्षके आगते सति छात्राः तूष्णीम् अभवन्. श्रीरामे वनं गते सति. तस्मिन् दिने मया किम् उक्तं यत् तव तु प्रत्ययस्य उपयोगः सर्वदा कर्तरि एव भवति. त प्रत्ययान्त यद् रूपं भवति तस्य उपयोगः सर्वदा कर्मणि प्रयोगे भवति इति मया उक्तं. किन्तु तत्र अपवादात्मकः अपि केचन नियमाः सन्ति. उदाहरणार्थम् एकं वाक्यं वदामि. गतः इति त प्रत्ययान्त रूपं. तत्र गत्यर्थक ये धातवः सन्ति तेषां योगे कर्तरि प्रयोगः अपि भवति, कर्मणि प्रयोगः अपि भवति. उदाहरणं वदामि. रामः वनं गतः इति कर्तरि प्रयोगः. तत्र त प्रत्ययान्त वस्तुतः कर्मणि प्रयोगः भवेत्, किन्तु गत्यर्थ ये धातवः तत्र कर्तरि अपि भवति, कर्मणि अपि भवति. रामः वनं गतः कर्मणि मध्ये कथं भविष्यति? रामेण वनं गतम्. उभावपि साधु प्रयोगः. अस्तु. अत्र गत्यर्थक धातु वर्तते इति कृत्वा कर्तरि प्रयोगः अपि कर्तुं शक्यं. कर्तरि प्रयोगस्य सति सप्तम्यौ अत्र उपयोगः. सप्तम्याम् अत्र उपयोगः. श्रीरामे
वनं गते सति अथवा गतवती सति, both way we can form the sentence. श्रीरामे वनं गते सति दशरथः प्राणान् अत्यजत्. कौसल्यायाम् आगतायां सत्यां सीता उत्थितवती. When Kaushalya came, Sita stood up. Okay. त्वयि आगते सति अहं गृहे न आसम्. वदन्तु अस्य कः अर्थः? When you arrived, I was not at home. When you were arrived. Okay. Correct. When you arrived, I was not at home. Yeah. Correct. अग्रिमम्. घंटायां वादितायां सत्यां सर्वे छात्राः गतवन्तः. प्राचीन काल में, मतलब प्राचीन हमारे जमाने. हाँ. When the bell rang, all students went. हाँ. समये प्राप्ते सर्वेपि छात्राः तस्यैव ध्वनिं शृण्वन् प्रतीक्षमाणाः भवन्ति स्म. कब कक्षा का समाप्ति, कब कक्षा की समाप्ति होगी करके. समये प्राप्ते सति सर्वे छात्राः गतवन्तः. एतादृशं भजगोविन्दे एकम् उदाहरणम् अस्ति, स्मरन्ति वा? प्राप्ते सन्निहिते काले नहि नहीं रक्षते. वक्रणकरणे. तदेव सति सप्तम्याः उदाहरणम्. संप्राप्ते सन्निहिते काले, काले कालः यमराजः, यमराजे सन्निहिते काले प्राप्ते सति, नाम यदा सन्निहितः काल, नियर टाइम, when time comes, that time, or when Yamaraj comes, that time Dukre Karne, while chanting of Dukre Karne will not protect us. That kind of meaning. Okay. समये प्राप्ते सर्वेपि छात्राः गतवन्तः. यदा समयः प्राप्तः तदा सर्वेपि छात्राः गतवन्तः इति अर्थः. वसन्तकाले संप्राप्ते कोकिलः कूजति. सरलमस्ति. यदा वसन्तकालः प्राप्नोति, संप्राप्तः भवति, तदा कोकिलः कूजति. We keep hearing it also from your side. Yes, from now also. What? The Kokilaha Kujati comes from your side. Yeah, I mean, even crows. Yeah, when spring arrives, the Kokilaha or cuckoos will coo. पुत्रेषु परीक्षायाम् उत्तीर्णेषु सत्सु माता संतुष्टा. When the son passed the examination, the mother was pleased or content. बहुवचनमस्ति सत्सु पुत्रेषु. When son. Indian parents नहीं है क्या? Yeah. पास होने पे कौन खुश होता है? हाँ, ये भी कर लेते हैं. अस्मासु आगतेषु सत्सु किमर्थं भवन्तः तूष्णीं स्थितवन्तः? हमारे आते ही. क्यों आप सब शांत हो गए? आप सब. हाँ. Why did you become quiet? Yeah. धनिकेन धने silent. दीयमाने इति भवेत्. तत्र किञ्चित् दोषः, टाइपो वर्तते. धनिकेन धने दीयमाने सति भिक्षुकाः आगताः. अत्र दीयमाने कः प्रत्ययः? शानच्. शानच् प्रत्ययः. अर्थः? When the rich person started giving money, the beggars arrived. When they were giving money, when dhanika, rich people were giving money. Na dhanikena, rich person was giving money. Yeah, when the rich person was giving money, the beggars arrived. Beggars arrived. Sarveshu shayaneshu satsu chorah graham pravishtavan. Samyak. Sadhu vartate. भक्तैः ध्याने क्रियमाणे सति वार्तालापं मा कुरु. While when the devotees were
meditating, don't talk. डोंट टॉक, वार्तालापं मा कुरु. Bhaktaihi is that is this is a कर्मणि प्रयोग. अत्र कर्मणि प्रयोगः वर्तते. भक्तै इति तृतीया. ध्याने क्रियमाणे सति, when ध्यान or when it was meditating, how it would be in karmani, how to form the sentence? ध्याने क्रियमाणे सति, by meditate, when the meditation was being done by the devotees. When the meditation was done by devotees, do not talk. Or when the meditation is being done or something by the devotees. Is being done, it would be correct because so that is not past tense. Okay. It is continuous. Rahuna Chandre Grasyamane Sati. Why there are typos, I don't know. Grasyamane Sati Bhojanam na karaniyam. Basically the lunar eclipse, right? When Rahu is on the moon, or when the Rahu is covering the moon, do not eat. बहूनि उदाहरणानि अत्र अहं प्रेषयिष्यामि, उपयोगाय भवति. Thank you so much. I have one question. So today we were solving this question paper. So it says Suchanam, in bracket it says Dattavan Rajan Sainikaha Dhavitvantaha. Rajan. Rajan. So I said Suchanam Dattavati Radni Sainikaha Dhavitvantaha. But Rajani अथवा Radni सूचनाम Dattavati. तवतु प्रत्यय खलु. दत्तवती सती किम अग्रिमम. No, सूचनाम दत्तवती राधनी सैनिकाः धावितवन्तः. आप कर्ता पहले भी रख सकते, बाद में रख सकते, संस्कृत में चलता है जी. सो इसका मीनिंग क्या है कि व्हेन राजा ने सूचना दी, राजा के सूचना देने पर सर्वे सैनिकाः धावितवन्तः, सब सैनिक दौड़े. When the king directed, the soldiers ran. Yeah, there was a debate. Somebody was saying कि ये दत्तवती राधनी नहीं होगा. They were saying something different. They said सैनिकों के सूचना पे ऐसे कुछ उल्टा बोल रहे थे. But it's like राजा की सूचना पे, right? राजा ने सूचना ये दी, यदा राजा सूचनाम दत्तवान, ऐसे उनको बताना था ना आपको. मतलब उन्होंने आपको ये जो सेंटेंस किया वहां राजन लिखा है, तो वहां राजन चेंज करना है क्या आपको? वो एक बार पिक्चर भेजिए. राजन सूचनाम है, ब्लैंक है और ब्रैकेट में दिया है दत्तवान कॉमा राजन. मतलब ये दो शब्दों की सती सप्तमी करनी है. तो राजनी अथवा राजनी ऐसा एक रूप होगा. राधनी है, राधनी ऐसा दो रूप होते हैं. तो राजनी सूचनाम दत्तवती सती सैनिकाः धावितवन्तः, ऐसा भी कर सकते. I'm confused. So Ragni is king also, Rajan is also king, or seventh case Rajani Radni iti seventh. सप्तमी राजन इति शब्द प्रातिपदिक राजन इति वर्तते. राजा राजानो राजानः, सप्तमी राजनी राज्ञी इति कृत्वा रूपाणि भवन्ति. अस्तु. 10 निमेषाः अवशिष्टा. एवमेव किमपि अधुना चिन्तनं पुनः कुर्मः. अद्य अनन्तरं कक्षां कुर्मः वा? अद्य नूतनं किमपि पठनीयं वा अथवा अभ्यासः करणीयः? सति सप्तमी भवेत् अथवा अन्येषां वाक्यानां वदन्तु. अभ्यासं
नूतनं पठनीयं वा? किं कुर्मः वदन्तु शीघ्रं. Don't have a preference. Okay, so we will do avartanam, and in next meeting we will do some chintanam. What we have studied यस्य च भावेन भावलक्षणं सति सप्तम्याः अधुना एव तस्य उपयोगः दृष्टः. यस्य च भावेन यदा एका क्रिया क्रियते क्रियान्तरं दर्शयितुं सति सप्तम्याः उपयोगः. गोषु दुह्यमानासु गतः दुग्धासु आगतः. दुह्यमानासु इति कंटिन्यूअस टेन्स, दुग्धासु इति पास्ट टेन्स. दुह्यमानासु गतः, he went while cows were being milked. Okay, and dugdasu agatah, when cows were milked, that time he came back. That was sentence. Then there were one vartikam we have already studied. Arhanam kartrutve, anarhanam akartrutve, tadvaiparitya. Arhanam kartrutve, when samartha person is able to do something, to show that arhanam kartrutvam, arha vyaktinam kartrutvam, samartha vyaktinam kartrutvam, we have to use sati saptami. Satsu taratsu asantah asate, सज्जनों के तरते हुए असंत लोग जो है वो यही रह जाते हैं. अनर्हाणाम अकर्तृत्वम, when we want to show incapability of anarha people, we can use saptami also. For example, asatsu tishtatsu, here saptami has used. Santah taranti, that is a common statement. But sometimes tad vaiparityam darshayitum api etadrushah प्रयोगः क्रियते. अर्हाणाम अकर्तृत्वे सत्सु तिष्ठत्सु असन्तः तरन्ति. वस्तुतः असन्तः न तरन्ति, किंतु वैपरीत्यम यदि दर्शनीयं चेत वाक्यं कर्तुं शक्यं. असंत लोग भी, असज्जन लोग भी तर जाते हैं. किनके रहते हुए? असज्जनों के रहते हुए. असज्जन लोग रह जाते हैं, बाकी के लोग तर जाते हैं, ऐसा अर्थ. अनर्हाणाम कर्तृत्वे, यदि person is not able to or he is not capable, still if we want to show his capability, that time also we can use 7 case. असत्सु तरत्सु संतः तिष्ठन्ति, मतलब असज्जनों के तरते हुए संत लोग रह जाते हैं. यहाँ असज्जनों का तरना दिखाया है, तो वैपरीत्यम दिखाते हुए भी हम सप्तमी विभक्ति यूज कर सकते हैं. षष्ठी च अनादरे, अनादर नाम डिसरिगार्ड, डिसरिगार्ड जब हम दिखाना चाहते हैं. जैसे कि रुदति, पुत्रे रुदति सह प्रावराजित, जब पुत्र रो रहा था तभी उन्होंने संन्यास ले लिया, है ना. तो यहाँ रुदति, इसके योग में षष्ठी भी होती है. जब अनादर है, अनादर दिखाना है, तब जाकर के षष्ठी भी होती है, सप्तमी भी होती है. रुदति इति सप्तमी, रुदतः सह प्रावराजित इति अर्थः. रुदन्तं पुत्रादिकम् अनादृत्य संन्यस्तवान् इति अर्थः. तस्य अर्थः अधीतः. स्वामी ईश्वर अधिपति दायादः साक्षी प्रतिभूः प्रसूतः, एतैः शब्दैः सह सप्तमी विभक्तिः प्रयोक्तव्या, षष्ठिः अपि प्रयोक्तव्या, षष्ठी अपि प्रयोक्तव्या. उदाहरणं किं? सः गवाम् ईशः अस्ति, धेन्वाम् अथवा धेनूनां मध्ये सह स्वामी, मतलब क्या? इसका अर्थ हो सकता है भगवान श्री कृष्ण इति एकः अर्थः, गोपः इति अर्थः. अथवा साक्षात् गवां पतिः यः भवति वृषभः, सः अपि अत्र स्वीकर्तुं शक्यः. मास्टर् इति शब्देन अर्थद्वयम् अत्र श्लेषः कर्तुम् अत्र उपयोक्तुं शक्यः अस्ति. गवां स्वामी, गवामीश्वरः, गवामधिपति इति शब्दत्रयम् उपयुक्तं. दायादः हिस्सेदार जिसको बोलते हैं. गवाम दायादः, गोषु दायादः, सप्तमी अपि षष्ठी अपि. गवाम इति षष्ठी, गोषु इति सप्तमी. प्रतिभूः, साक्षी इत्येषां सर्वेषाम् उपयोगः अत्र कर्तव्यः. एतेषां शब्दानां योगे षष्ठी अपि सप्तमी अपि इति स्मरन्तु, तावदेव. तथा च आयुक्त कुशलाभ्यां च असेवाभ्याम्, आयुक्त कुशल इति शब्दानां प्रयोगः यदा भवति तदा षष्ठी अपि सप्तमी अपि करणीया. किंतु कदा आसेवायां
आसेवायाम् इति वक्तव्यम्। आसेवायां नाम यदा सः संयुक्तः भवति, संलग्नः भवति, सेवायां नाम आसमन्तात् सेवायां रतः भवति तदा। उदाहरणं किं? सः आयुक्तः, आयुक्तः नाम संलग्नः, व्यापारितः, कुत्र? हरिपूजने, अथवा सः आयुक्तः, सः संलग्नः हरिपूजनस्य। उभयतः वाक्यं कर्तुं षष्ठी अपि सप्तमी अपि। तथैव आसेवायां किम्? आसेवायाम् इति पदं किमर्थं स्थापितम् इति कृत्वा उच्यते आयुक्तः गौः शकटे इति। तत्र यत्र सेवा न वर्तते, डीप्ली एब्सॉर्ब्ड इत्युक्ते आसेवा। आसेवा इत्युक्ते डीप्ली एब्सॉर्ब, राइट? हाँ, तो जहाँ वैसा वाला भाव दिखाना है, जहाँ आसेवा दिखाना है, वहाँ षष्ठी भी होगी, सप्तमी भी होगी। लेकिन जहाँ आसेवा नहीं, वहाँ केवल सप्तमी होगी। उदाहरण किम? आयुक्तः गौः शकटे। शकटे गौ इति वस्तुतः संलग्नः, किन्तु किञ्चिदेव, ईषदेव इति अर्थः। गौः नाम धेनुः शकटे कदापि संलग्ना न भवति। वृषभाः एव भवन्ति खलु, किन्तु कदाचित् आवश्यकता भवति गामयोपि योजयामः इति कृत्वा आसेवा इति नास्ति, डीप्ली एब्सॉर्ब्ड नास्ति इति कृत्वा तत्र षष्ठी न कर्तुं शक्या। शकटस्य इति न कर्तुं शक्यं, केवलं शकटे इति अर्थः। यतश्च निर्धारणम् इदमपि अधीतं। जाति गुण क्रिया संज्ञाभिः एतैः यदा पृथक्करणं भवति, निर्धारणं यतः भवति, ततः षष्ठी सप्तमी च भवति। उदाहरणं किं? नृणां ब्राह्मणः श्रेष्ठः, अथवा नृषु ब्राह्मणः श्रेष्ठः। षष्ठी अपि सप्तमी अपि। पाण्डवेषु युधिष्ठिरः धर्मज्ञः, धर्मपः, धर्मं पालयति इति धर्मपः। गोपः तद्वत् धर्मपः। गवां गोषु वा कृष्णा बहुक्षीरा। गोषु कृष्णा नाम्नि कपिला गौ यः वर्तते, या वर्तते, सः बहुक्षीरा भवति इति अर्थः। मनुष्याणां मनुष्येषु वा क्षत्रियः शूरतमः। अत्रापि गुणः प्रदर्शितः।